व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्ण अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पञ्चमाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य तेन क्रीतमिति सूत्रस्य व्याख्यानं भवति। तेन क्रीतमिति सूत्रे अत्र ठञ् प्रभृतयः त्रय प्रत्ययः अत्र त्रयोदश प्रत्यय क्षम्यतां ठयादयः त्रयोदश प्रत्ययाः प्राकृताः वर्तन्ते। येषाम् इतः प्रभृति समर्थ विभक्तयः प्रत्ययार्थाश्च निर्दिश्यन्ते। अर्थात ये त्रयोदश प्रत्ययाः ठयादयः इतः पूर्वं विहिताः वर्तन्ते तेषाम् इतः प्रभृति समर्थ विभक्तयः प्रत्ययार्थाश्च तेषामपि निर्देशः क्रियते। फलतः तेन इति तृतीया समर्थात् अर्थात तृतीयान्तात् प्रातिपदिकात् क्रीतम इत्यस्मिन् अर्थे यथा विहितम् अर्थात यस्याः प्रकृतेः यः प्रत्ययः सूत्र विशेषेण भवति सः प्रत्ययः तत्र विधीयते। यथा सप्तत्याक्रीतम् साप्ततिकम् अशीत्याक्रीतम् आशीतिकम् निष्कैः क्रीतम् नैशिकम् पणिना क्रीतम् पाणिकम् पादेन क्रीतम् पादिकम् माशेन क्रीतम् माशिकम् शतेन क्रीतम् शत्यम् शतिकम् एवं द्वाभ्यां क्रीतम् द्विकम् त्रिभिः क्रीतम् त्रिकम् एवं रूपेण एते प्रयोगाः दर्शिताः वर्तन्ते। अत्र सप्तत्याक्रीतम् अशीत्याक्रीतम् निष्केण क्रीतम् एवं पणेन क्रीतम् परादेन क्रीतम् माशेन क्रीतम् इत्यत्र अत्र किं भवति तत्र ठञ् प्रत्ययः अत्र भवति। तो ठञ् प्रत्यय कृते सति अत्र एतेषां तादृशं रूपं जायते। तत्र ठक् प्रत्यय भवति क्षम्यताम् अर्हाद गोपुच्छ संख्या परिवाणा ठक् अत्र संख्यावाचकः परिवाणः ठक् प्रत्ययः। एवमेव अत्र असमासे निष्कादिभ्यः इत्यनेन निष्क शब्दात् तत्र प्रत्ययः भवति। तेन नैष्किकं पाणिकं पादिकं माशिकम् अत्र असमासे निष्कादिभ्यः इति सूत्रेण ठञ् प्रत्ययस्य विधानं भवति। एवमेव अत्र शत्यं शतिकम् इत्यत्र शताच्च ठन्यता वशते इति रूपेण अत्र यत् प्रत्यये शत्यं ठन् प्रत्यये शतिकम् इति रूपं वर्तते। एवमेव संख्या अतिशदन्तायाः कन् इति सूत्रेण अत्र कन् प्रत्यये कृते सति द्विकम् त्रिकम् इति रूपं जायते। तेन इति मूल्यात् करणे तृतीया समर्थ विभक्ति अत्र वर्तते। अर्थात करणे तृतीया
करणानां साधनम् अत्र वर्तते मूल्यम् अन्यत्र अनभिधानात् न भवति तेन देवदत्तेन कृतं पाणिना कृतम् अत्र न भवति अनभिधानात् द्विवचन बहुवचनान्तात् प्रत्ययो न भवति प्रस्थाभ्यां कृतं प्रस्थैः कृतम् अत्रापि अनभिधानादेव अतः प्रथमान्तेनैव तत्र क्षम्यतां तत्र एकवचनान्तेनैव भवति तेन निष्केण कृतं पणिना कृतं पादेन कृतं माशेन कृत्येव स्यात् निष्कैः कृतं या निष्काभ्यां कृतं पणिभ्यां कृतं अथवा पणिभिः कृतं पादाभ्यां कृतं पादैः कृतं माशाभ्यां कृतं माशैः कृतं अत्रापि न भवति अनभिधानात् इति काशिकाकारः अत्र समाधानं वदति यत्र तु प्रकृत्यर्थस्य संख्या भेदापगमे प्रमाणमस्ति एवं किमपि स्वरूपं वर्तते तत्र द्विवचनान्तादपि भवति यथा द्वाभ्यां कृतं द्विकं त्रिकं पंचकम् एवं तथा मुद्गैः कृतं मौदिकं माशेन तत्र माशैः कृतं माशिकं न एकेन मुद्गेन क्रयः संभवति न एकेन माशेण क्रयः संभवति इति कृत्वा अत्र बहुवचनान्तत्वेनापि कार्यं भवति एवं रूपेण एतस्य समाधानम् अत्र काशिकाकारेण दत्तं वर्तते भाष्यकारः एतस्य विषये स्वीयं व्याख्यानं विदधाति सः कथयति तेन क्रीतम् इति करणात् तेन क्रीतम् इत्यत्र तृतीयान्तं यत् पदं भवति तत्र करणे तृतीया वर्तते अर्थात् तत्करणं भवति अर्थात् तत्र क्रिय वस्तु प्रति तत् साधनं भवति तो यत् साधनं यत्र नास्ति कर्तृत्वेन विवक्षितं वर्तते बहुत्रां तृतीयान्तं पदं तत्र न भवति अतएव अत्र देवदत्तेन कृतं यज्ञदत्तेन कृतम् अत्र यद्यपि तृतीयान्तं पदं देवदत्तेन यज्ञदत्तेन किन्तु अत्र कर्तृतृतीया वर्तते करणतृतीया नास्ति तस्माद्धेतुः अत्र कार्यं न भवति अर्थात् अत्र प्रत्ययः न भवति अकर्त्रे कान्तात् इति वक्तव्यम् इयमाभूत् देवदत्तेन पाणिना क्रीतम् अत्रापि न भवति अत्र पाणिः यत्र यद्भवति यद्यपि तत्करणं वर्तते किन्तु कर्तृ एकान्तात् कर्तृवयवत्वात् तत्र कार्यं न भवति अस्मात् हेतुः अत्रापि प्रत्ययः न जायते संख्यैकवचनात् द्विगोश्चोपसंख्यानम् संख्यैकवचनात् द्विगोश्चोपसंख्यानम् संख्याया इति वक्तव्यम् तेन किं भवति यहापि यथा स्यात् अर्थात् संख्यायां तत्र बहुत्वादपि भवति एकवचनादपि भवति बहुवचनादपि भवति संख्या एकवचनात् द्विगोश्च एवं संख्या अर्थात् संख्या तत्र एकत्र द्वित्व बहुत्वा यत् स्वरूपं वर्तते संख्याः तत्रापि द्विगोः तत्र एकवचनादपि भवति यथा पंचभिः कृतं पंचकं किं पुनः कारणं न सिद्ध्यति एकवचनान्तादिति वक्ष्यते तस्यां परस्तात् अपकर्षः एकवचनात् तस्य एकवचनात् इत्यस्य परस्तात् अपकर्षः भवति एकवचनान्तादिति वक्तव्यम् तेन किं भवति शूर्पाभ्यां कृतं शूर्पैः कृतम् अत्र भवति शूर्पेण कृतम् इत्यत्र भवति द्विगोश्चेति वक्तव्यम् तेन यहापि स्यात् द्वाभ्यां शूर्पाभ्यां कृतं द्विशूर्पम् अर्थात् यत्र द्विगुसमासः तेन तत्र भवति द्वयोः शूर्पयोः समाहारः द्विशूर्पम् द्विशूर्पाभ्यां कृतं या द्वाभ्यां शूर्पाभ्यां कृतं द्विशूर्पं त्रिशूर्पम् एवं रूपेण भवति अत्र समाहारे द्वन्द्व समासः वर्तते यदा एकवचनान्तात् इत्युच्यते तर्हि मुद्गैः कृतं मौद्गिकं माशैः कृतं माशिकम् एतस्य सिद्धिर्न भवितुमर्हति तदा उच्यते परिमाणस्य संख्यायाः यदेकवचनं तदन्तात् इति वक्तव्यम् परिमाणस्य संख्या यदेकवचनम् अर्थात् परिमाणवाची या संख्या परिमाणस्य संख्या यत् एकवचनं तदन्तात् इति वक्तव्यम् तेन परिमाणस्य या संख्या तस्य यत् एकवचनं तत्रैव स्यात्
तात्पर्यं किमस्ति परिमाणस्य या संख्या तस्या यद वाचकं द्योतकं वा एकवचनं तदन्तात् इति वक्तव्यं वचनात् मुद्गादीनां दिवादीनां च अप्रतिषेधः वर्तते। अतः मुद्गैः इत्येव तत्र भवति। यतोहि कारणं किमस्ति तत्र कार्यम् एवम् अस्ति। तस्य विषये भाष्यकारः वदति तत्र हि एक वचनान्तादिति वक्तव्यं तस्मिन् च क्रियमाणे बहु वक्तव्यं भवति। एक वचनादिति वक्तव्यं तस्मिन् च क्रियमाणे बहु वक्तव्यं भवति। बहु वक्तव्यं भवति अस्माद् हेतोः बहु न वक्तव्यं कस्मात् न भवति शूर्पाभ्यां क्रीतं शूर्पैः क्रीतं शूर्पेण क्रीतम् इति बहु वक्तव्यं भवति। अतः बहु अत्र न वक्तव्यम्। उच्यते अत्र पूर्वमेव एतस्य विषये समाधानं दत्तं वर्तते उक्तं वा इति वचनेन भाष्यकारः समादधाति। किम् उक्तमस्ति अनभिधानात् इति। अत्र अनभिधानं वर्तते अर्थात् तत्र द्विवचनान्तात् बहुवचनान्तात् एवं बहुताः ये परिमाणवाचकाः शब्दाः तैः न भवति इत्यर्थः। अनभिधानात् इति यद्येवं करणात् अकर्त्रेकान्तात् इत्यपि न वक्तव्यम्। यत्र अकर्त्रेकान्तात् करणात् कर्तृभिन्नात् करणात् तत्तृतीयान्तात् इत्यपि न वक्तव्यं। कथं कर्तुः कर्त्रेकान्तात् वा कस्मात् न भवति अनभिधानात्। यत्र कर्त्रेकान्तत्वं कर्तुः वर्तते तत्रापि न भवति तत्रापि अनभिधानं वर्तते। एवं एतस्य विषये अत्र भाष्यकारः अपि कथयति वस्तुतः अनभिधानात् इति भाष्योक्तमेव साधु। यतो यत्र अनभिधानात् इति विषये कैयटः किञ्चित् स्वकीयं विचारं प्रस्तौति। वृत्तौ संख्या विशेष अनवगमात् यद्वाभ्यां क्रीतं या अथवा तत्र द्विकम् इति तत्र कृतं वर्तते किन्तु शूर्पाभ्यां क्रीतं शूर्पैः क्रीतं शूर्पेण क्रीतं शौर्पिक तत्र शौर्पकम् इत्येव स्यात्। तत्र द्युत्तबहुत्वस्य प्रतीतिः न भवितुमर्हेत् तत्र शौर्पिकम् इत्यनेन। अस्माद् हेतोः अत्र शौर्पकम् इत्यनेन हेतोः शूर्पादन्यतरस्याम् अत्र शूर्पादयन्यतरस्याम् इति सूत्रेण अत्र अय् प्रत्ययः भवति शूर्पशब्दात् तेन शौर्पकम् इति रूपं तस्य जायते। अस्माद् हेतुः एतस्मिन् विषये एतत् समाधानम् अत्र कृतं भगवता भाष्यकारेण अत्र वर्तते। अतएव अत्र न भवति अयमेव तत्र हेतुः वर्तते अनभिधानस्य इति कैयटाशयः। एकत्व संख्या युक्ते चार्थे तेषां स्वभावतः वृत्त्या एकवचनान्तेभ्यो एव प्रत्ययः द्व्यादेशु शब्दः लुप्तायाम विभक्तो सुप्रवृत्ति निमित्त भूतां संख्याम् अवगमयन्ति इति तेभ्यः प्रत्ययः भवत्येव। एकया मुद्गादि व्यक्तया कया तक्रया संभवात् बहुवचनान्तादेव तत्र प्रथमा मुद्गैः कृतम् इत्येव भवति। एवमेव यदा तु जाति शब्दत्वं मुद्गादीनाम् अभ्युपेयते तदा एकवचनान्तेभ्योऽपि प्रत्ययः भवति। ननु यत् निष्केण कृतं तस्य निष्को वस्नो भवति। तो सोस्यांशवस्न भृतयः इत्यनेन प्रत्ययः सिद्धः इति नार्थो अनेन योगेन तत्र भिन्नसूत्रेण प्रत्ययः स्यात्। कथम् अत्र एतस्य अत्र कथनं वर्तते एतद्विषये समादधातु अत्र यस्य शतं मूल्यं न भवति अथ च तेन शतं क्रीतं कार्यवशात् तदर्थम् इदम्। अर्थात् यस्य शतं मूल्यं नास्ति तस्मात् अधिकं मूल्यं भवति किन्तु तत्र तेन शतेनैव क्रीतं कार्यवशात् अर्थात् तस्य मूल्यं तत्र न्यूनं वर्तते किन्तु तस्य वस्तुनः आवश्यकता वर्तते। यः तत्र विक्रेता वर्तते शतमूल्येन एव तत्र अल्पमूल्यस्य वस्तुनः अपि शतं मूल्यं कथयति। तस्माद् हेतोः शतेन तद्मूल्यं तद्वस्तु यत् क्रीतं भवति तत् शतिकं सत्यं वा भवति इति एतदर्थम् एतत् सूत्रं वर्तते। तो एवं एतस्य सूत्रस्य व्याख्यानं भगवता भाष्यकारेण कृतम्।
अग्रे सूत्रम वर्ते तस्य निमित्तं संयोगोत्पातौ। तस्य निमित्तं संयोगोत्पातौ इति सूत्र विषये अत्र काशिकाकारः भवति तस्य इति षष्ठी समर्था निमित्तम इत्येतस्मिन् अर्थे यथा विहितं प्रत्ययो भवति। अर्थात् षष्ठ्यन्तात् प्रातिपदिकात् निमित्तम इत्यर्थे यथा विहितं प्रत्ययो भवति। अर्थात् यत्तन्निमित्तं संयोगश्चेत् स भवति उत्पातौ वा। यत्तन्निमित्तं संयोगः चेत् स भवति उत्पातौ स उत्पातः स्यात्। यथा संयोगः सम्बन्धः प्राणिनां शुभाशुभ सूचकः संयोगः एव। यथा महाभूत परिणामः उत्पातः। उत्पातो नाम महाभूत परिणामः। महाभूत नाम तत्र आकाश वायुरग्नि वायु तत्र पृथ्वीनाम एतेषां यः परिणामः वर्तते सैव उत्पातः कथ्यते। शतस्य निमित्तं धनपतिनः संयोगः शत्यः शतिकः साहस्रः। अत्र शत्यः शतिकः इत्यत्र यत् प्रत्ययः ठन् प्रत्ययः साहस्रः अत्र अण् प्रत्ययः। उत्पातः खल्वपि शतस्य निमित्तम् उत्पातः दक्षिणाक्षि स्पन्दनम्। अतः शतस्य निमित्तम् उत्पातः किं नाम दक्षिणाक्षि स्पन्दनम्। तत्र शत्यं शतिकं वर्तते साहस्रं वर्तते। अर्थात् दक्षिणाक्षि स्पन्दनेन शतस्य लाभः भवति सहस्रस्य लाभः भवति इति कृत्वा तथा उक्तं वर्तते। तस्य निमित्त प्रकरणे वातपित्तश्लेष्मभ्यः शमनकोपनयोः उपसंख्यानम्। तस्य निमित्त प्रकरणे वात पित्त श्लेष्म नाम कफः एतत् शमनकोपनयोः अपि उपसंख्यानं भवति। वातस्य शमनं कोपनं वा वातिकं पित्तस्य शमनं कोपनं वा वैदिकं श्लेष्मस्य तत्र शमनं कोपनं वा श्लैष्मिकम् अत्र सर्वत्र ठञ् अत्र प्रत्ययः भवति। अत्र एतस्मिन् स्थले अत्र ठक् प्रत्ययः भवति। एवं रूपेण एतेषाम् अत्र कथनं वर्तते। अत्रैव एकं वार्तिकं स्मरति काशिकाकारः सन्निपाताच्चेति वक्तव्यम्। सन्निपातस्य निमित्तं तत्र सन्निपातस्य निमित्तम् अत्र शमनं कोपनम् इति सान्निपातिकम् एव रूपेण अत्रापि ठक् प्रत्ययः भवति। एवं रूपेण एतस्य विषये चिन्तनं वर्तते। भाष्यकारः अत्र किं विचारयति तावद् वदामः। भाष्यकारः कथयति संयोगोत्पातयोः को विशेषः। संयोगः भवति यथा कस्यचित् उत्पातः संयोगः तद् स उत्पातः एव। यदा स उत्पातः भवति तस्य संयोगः भवत्येव। अतः अत्र संयोगोत्पातयोः कः विशेषः भवति तदा उच्यते संयोगो नाम स भवति य इदं कृत्वा इदम् अवाप्यत इति। इदं कृत्वा इदम् अवाप्यत इति संयोगः कथ्यते। उत्पातो नाम स भवति यादृच्छिको मेदो वा छेदो वा पद्यं वा पर्णं वा। यादृच्छिकः नाम तत्र यस्य विषये काचन संभावना न कृता भवेत् एवमेव अतर्कितोपनतः यादृच्छिकः तस्य भेदो वा भवेत्। भेदः अत्र वस्त्रादेः भेदः स्यात् उपानदादेः छेदः स्यात् भाविनः शुभस्य अशुभः वा अत्र स्वरूपं स्यात्। तो एवं रूपेण भेदः छेदः पद्मं वा पर्णं वा यत् किमपि स्यात्
सा यादृच्छिका कथ्यते इति तस्य तात्पर्यं वर्तते। यथा पूर्वम् उक्तम् आसीत् काशिका ग्रन्थे यद् उत्पात शब्दस्य किं तात्पर्यम्, तो भाविनः शुभस्य अशुभस्य वा सूचकः। अग्रे एतत् कार्यं दृष्ट्वा एतत् तत्र उत्पातं दृष्ट्वा अस्माकं शुभं स्यात् या एवं उत्पातं दृष्ट्वा अस्माकं अशुभं स्यात्। यथा कस्यचित् पुरुषस्य दक्षिणाक्षिस्पन्दः तर्हि सः शुभसूचकः भवति, चेत् वामाक्षिस्पन्दः तर्हि अशुभसूचकः भवति। अयमेव उत्पातः। अतएव उत्पात शब्दस्य अर्थः कैयटेन विहितः भाविनः शुभस्य अशुभस्य वा सूचकः अर्थः उत्पातः वर्तते। तस्य च निमित्तं फल विशेष विषय बुद्ध्युत्पत्ति हेतुत्वात्। तस्य निमित्तं कथं भवति, फल विशेष बुद्ध्युत्पत्ति हेतुः भवति सः, न तु फलं प्रति कारणं, न तु फलं प्रति कारणत्वात् भवति। तो एवं एतस्य विषये अत्र कस्य वर्तते। अग्रे तावत् वार्तिककारः कथयति तस्य निमित्त प्रकरणे वात पित्त श्लेष्मभ्यः शमन कोपनयोः संख्यान। तो तस्य निमित्त प्रकरणे अर्थात तस्य निमित्तम इति सूत्रस्य विषये तत्र वात शब्दात् पित्त शब्दात् श्लेष्मन शब्दात् तत्र शमनार्थे कोपनार्थे चापि अत्र प्रत्ययः भवति। तेन वातस्य शमनं कोपनं वा वातिकं, पित्तस्य शमनं कोपनं वा पैतिकं, श्लेष्मणः तत्र शमनं कोपनं वा श्लैष्मिकम् इति एवं रूपेण एते प्रयोगाः अत्र दत्ताः वर्तन्ते। अत्रैव एकम् अपरमपि वार्तिकं वर्तते सन्निपाताच्च, सन्निपात शब्दादपि सन्निपातस्य शमनं कोपनं वा सान्निपातिकम् एवं एतस्य प्रयोगः अत्र दत्तः वर्तते। तो इत्थम् एतस्य सूत्रस्य व्याख्यानम् अत्र सम्पद्यते। अग्रे तावत् सूत्रं वर्तते गोध्वचो संख्या परिमाणाश्वादेर्यत्। एतत् सूत्र विषये अत्र काशिकाकारः वदति गो शब्दात् द्वच यत् प्रातिपदिकम् तस्मात् संख्या परिमाणाश्वादि विवर्जितात् प्रातिपदिकात् यत् प्रत्ययः भवति इति सूत्रार्थः। तस्य निमित्तं संयोगोत्पातौ इति संपूर्णं सूत्रम् अत्र अनुवर्तते। तेन षष्ठ्यन्त्याद् गो शब्दात् इति वक्तुं शक्यते। तो षष्ठ्यन्ताद् गो शब्दात् षष्ठ्यन्त्याद् द्व्यच प्रातिपदिकात् इत्येवम् अर्थः करणीयः। अतएव अत्र गोर्निमित्तं गो एवमेव तत्र गोर् अत्र यत् स्वरूपं वर्तते यत् गोः निमित्तं संयोगः उत्पातो वा इति गभ्यः। अत्र यत् प्रत्यय गो शब्दात् जातः तो गभ्यः इति भवति। एवं द्व्यच शब्दः यथा धन इति शब्दः वर्तते, तो धनस्य निमित्तं संयोगः उत्पातो वा फलं यत् तत् धन्यं भवति। धन शब्दात् अत्र यत् प्रत्ययः जायते अनेन सूत्रेण। एवं स्वर्गस्य संयोगः उत्पातो वा अत्रापि स्वर्ग शब्दोऽपि द्व्यच वर्तते, अतः स्वर्गं भवति। एवं यशः शब्दः आयुष शब्दः यशसः संयोगो निमित्तं संयोगो वा उत्पातो वा आयुषः संयोगो वा उत्पातो वा एवं अत्र सर्वत्र अत्र एतत् कार्यं सिद्धः। अत्र विषये
द्व्यच विषयेपि चिन्तनं वर्तते यथा पूर्वोक्तमेव धान्यं स्वर्गं यशस्यम् एवम् अत्र अग्रे वर्तते ब्रह्मवर्चसादुपसंख्यानं ब्रह्मवर्चस शब्दादपि तत्र निमित्तम् इत्यादिषु अर्थेषु अत्र यत् प्रत्ययः भवति ब्रह्मवर्चसस्य निमित्तं गुरुणा संयोगः ब्रह्मवर्चस्यम् अत्रापि यत् प्रत्ययः अश्व अस्मन् गण ऊर्जा उमा वसु वर्ष भंग एते शब्दाः अश्वादिगणे पठिताः सन्ति एतेभ्यः सर्वकार्यं वर्तते। तो एवं रीत्या एतस्य सूत्रस्य व्याख्यानम् अत्र भगवता अत्र काशिकाकारेण अत्र विहितम्। एतस्य विषये अत्र काशिका भाष्यग्रन्थे उच्यते यत् प्रकरणे ब्रह्मवर्चसाच्च यद्यपि यत्र संख्या परिणामवादि शब्दान् विहाय अश्वादिगण पठितान् शब्दान् विहाय यह गो शब्दः यश्च त्यच शब्दः तस्मात् अत्र यत् प्रत्ययः भवति किन्तु अस्मिन् यत् प्रकरणे ब्रह्मवर्चस शब्दादपि यत् प्रत्ययः भवति यत् प्रकरणे ब्रह्मवर्चसाच्चोपसंख्यानं कर्तव्यम् अर्थात् ब्रह्मवर्चसादपि यत् प्रत्ययः विधातव्यः तेन ब्रह्मवर्चसस्य निमित्तं संयोगः ब्रह्मवर्चस्यः उत्पातो वा एवम् अत्र भवति। अत्र ब्रह्महस्तिभ्यां वर्चसः इति सूत्रेण अत्र अच् समासान्त प्रत्ययः वर्तते यद्यपि अत्र षष्ठी तत्पुरुषसमास ब्रह्मणः वर्चः ब्रह्मवर्चसम् अत्र वर्तते किन्तु अत्र अप्रत्ययः ब्रह्महस्तिभ्यां वर्चसः इति सूत्रेण समासान्त अच् प्रत्यये ब्रह्मवर्चस शब्दः अकारान्तः भवति यदि सामान्यरूपेण वर्चस शब्दः सकारान्तः वर्तते इति एवं रूपेण एतस्य व्याख्यानं कैयटेन विहितम्। अग्रे सूत्रं वर्तते तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते। अत्र सूत्रे किं विचारः कः विचारः वर्तते अत्र उच्यते अत्र वार्तिकमपि एकमस्ति तदस्मिन् दीयते स्म इति च। पूर्वम् एतस्य सूत्रस्य काशिका ग्रन्थदिशा विचारः क्रियते। काशिका ग्रन्थे कथं भूतः अत्र विचारः आयातः अत्र विषये अत्र अस्ति गो शब्दात् व्यस् शब्दात् प्रातिपदिका संख्या परिमाणात् अश्वादि विवर्जितात् अर्थात संख्यावाची यह प्रातिपदिक यह संख्यावाची परिमाणवाची यह प्रातिपदिका वर्तते एवं अश्वादिगण पठिताः शब्दाः अपि न स्युः। एवं अत्र विचारः आयाति। अत्रैव प्रयोगः यः दत्तः वर्तते पूर्वं तु इत्थमुच्यते यत् अयं यत् प्रत्ययः ठयादि प्रत्ययानाम् अपवादः भवति स्वस्य विषये तेन गोर्निमित्तं संयोगोत्पाते वा गव्यः तु गो शब्दात् यत् प्रत्यये कृते सति गव्यः रूपं जायते। एवं द्व्यच शब्दा विषये तत्र धन शब्दः स्वर्ग शब्दः विशस् शब्दः आयुष शब्दः यत्रापि अत्र यत् प्रत्ययः कृतः वर्तते। एवं असंख्या परिमाणाश्वादे यत्र निषेधात् पंचानां निमित्तं पंचकम सप्तकम अष्टकम परिमाण विषय तत्र प्रास्तिकम खारीकम अश्वाद विषय आश्विकः एवं ब्रह्मवर्चस शब्दात् ब्रह्मवर्चस निमित्तं तत्र व्याख्यातं वर्तते। अत्र अश्वादिगण विषये अत्र अश्व शब्दस्य स्मन शब्दस्य गण ऊर्जा ऊर्णा उमा वसु वर्ष रंग एतेषां शब्दानाम् अत्र पाठः वर्तते येषां विषये चिन्तनम् आयातम्। भाष्यकारः अत्र अधिकं न वक्ति केवलम् एतदेव प्रस्तौति तदस्मिन् दीयते स्म इति च इति वार्तिकमाध्यमेन स कथयति तदस्मिन् दीयते स्मै
इति वक्तव्यम् अर्थात एतस्मिन् अर्थे अत्र कार्यं वर्तते पंचवृद्धिर्वा आयो वा लाभो वा शुल्को वा उपदा वा दीयते अस्मै इति विग्रहे अत्र पंचन शब्दात् अत्र प्रत्ययः भवति तेन पंचकः सप्तकः अष्टकः नवकः दशकः एवं रूपेण अत्र प्रयोगः भवति यतोहि अत्र एतत् सूत्रं यद् वर्तते यस्य विषये यथा पूर्वमेव प्रतिपादितम् आसीत् तत्र काशिकाकार तो काशिकाकार अत्र कथयति प्रथमान्तात् सप्तम्यर्थे यथा विहितः प्रत्यत्र भवति यत्तत् प्रथमा समर्थं वृद्ध्यादि चेत् तद्दीयते दीयते इत्येतत् एकवचनान्तं वृद्ध्यादि प्रत्येकं संबध्यते तत्र यद् अधर्मेण उत्तमरणाय मूलधनातिरिक्तं देयं तद्वृद्धि शब्देन उच्यते ग्रामादिषु तत्र स्वामिग्राह्यः भागः तत्र आयः कथ्यते एवं पटादीनाम् उपादान मूलात् अतिरिक्तं द्रव्यं तत्र लाभः भवति यदा पटादेः तत्र विक्रयः भवति तत्र येन मूल्येन तत् पटादिकं क्रीतम् आसीत् तद् मूलधनात् अधिकं यद्धनं यद्द्रव्यलाभः स लाभ शब्देन उच्यते रक्षा निर्देशः राजभागः अत्र शुल्कः भवति अत्र उत्कोच शब्दः एव उपदा शब्देन उच्यते तो पंच अस्मिन् वृद्धिर्वा आयो वा लाभो वा शुल्को वा उपदा वा दीयते इति पंचकः सप्तकः शत्या शतिका अत्र पंच शब्दात् सप्त शब्दात् अत्र कन् प्रत्ययः वर्तते शत शब्दात् अत्र यत् प्रत्ययः अय प्रत्ययः वर्तते एवमेव सहस्र शब्दात् इत्थम् अत्र विचारः आयाति चतुर्थ्यर्थे उपसंख्यानम् इत्यपि एकं वार्तिकम् अत्र वर्तते पंचास्मै वृद्धिर्वा आयो वा लाभो वा शुल्को वा उपदा वा दीयते इति पंचकादेव दत्तात् अत्र चतुर्थ्यन्तादपि अत्र वर्तते किन्तु अत्र सिद्धं तु अधिकरणत्वेन विवक्षितत्वात् एतत् सर्वं सिद्धं भवति अधिकरणत्वेन विवक्षायाः तत्सत्त्वात् तेन समम् अब्राह्मणे दानम् इति एवं रूपेण अत्र एतस्यापि सिद्धिः जायते इत्थं यथा काशिकाकारेण व्याख्यातं तस्यै विषये अत्रापि तदस्मिन् दीयते अस्मै इत्यपि भवति तो तद् अस्मिन् दीयते अस्मै च इत्यपि वक्तव्यं वर्तते पंचवृद्धिर्वा आयो वा लाभो वा शुल्को वा उपदा वा दीयते अस्मै यस्मै अस्मै दीयते इति पंचकः सप्तकः अष्टकः नवकः दशकः इति तस्य संज्ञा भवति अत्र उत्तमरणस्य तत्तर्हि उपसंख्यानम् एतत् कर्तव्यं वा अथवा न कर्तव्यम् इत्यपि तत्र सन्देहः वर्तते अग्रे तावत् तत्र विचारः भवति यत् एतस्य विषये तदस्मिन् दीयते अस्मै इति वक्तव्यं वा न वा तर्हि उपसंख्यानं कर्तव्यम् उच्यते न कर्तव्यं तर्हि कथम् एतस्य तत्र अर्थस्य लाभः स्यात् इत्यपि चिन्तनमस्ति तदा उच्यते यद्धि यस्मै दीयते तत् अस्मिन्नपि तद्दीयते यद्धि यस्मै दीयते तत् अस्मिन्नपि तस्मिन्नपि तद्दीयते तत्र तदस्मिन् दीयते इत्येव सिद्धं पृथक्तया अन्यस्य कथनस्य आवश्यकता नास्ति अनया रूपेण अनया ज्ञायते यत् अस्मै इत्यर्थे तत्कार्यं भवति तो एवं अत्र विचारः सञ्जातः अतएव अत्र चिन्तितं वर्तते किं चिन्तनमस्ति तत्र एवं विचारः कृतः वर्तते यत् संप्रदानमेव दानक्रियापेक्षया अधिकरणत्वेन विवक्षते संप्रदाने एव दानक्रियापेक्षया अधिकरणत्वेन विवक्षते यथा अत्र उक्तं समम् अब्राह्मणे दानम् एवं रूपेण अत्र
अब्राह्मणे दानम इत्यत्र सप्तम्यन्तेन तत्र निर्देशः भवति। इत्थम् अत्र एतेषु सूत्रेषु सम्यक् विचारः भगवता भाष्यकारेण कृतः। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।